श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम्। नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं। जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः। लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा। लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम्। आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो। सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा। ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति। नारायणं स्तोत्रमेतत्समाहिता न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा। नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रं पठित्वा तु विष्णुलोकं स गच्छति। श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम्। नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं। जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः। लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा। लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम्। आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो। सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा। ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति। नारायणं स्तोत्रमेतत्समाहिता न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा। नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रं पठित्वा तु विष्णुलोकं स गच्छति। श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम्। नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा
कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायण प्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रं पठित्वा तु विष्णुलोकं स गच्छति श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे मुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायण प्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रं पठित्वा तु विष्णुलोकं स गच्छति श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे मुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायण प्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः
लक्ष्मीपते पादयुगम् नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादि सम्पदम् शत्रुनाशं कुरु क्षिप्रम् दारिद्र्यं हर मे प्रभो सुख दुःख प्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगम् नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादि सम्पदम् शत्रुनाशं कुरु क्षिप्रम् दारिद्र्यं हर मे प्रभो सुख दुःख प्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगम् नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादि सम्पदम् शत्रुनाशं कुरु क्षिप्रम् दारिद्र्यं हर मे प्रभो सुख दुःख प्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः
सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे मुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदम् शत्रुनाशं कुरु क्षिप्रम् दारिद्र्यं हर मे प्रभो सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे मुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायणप्रियै दारिद्र्यदुःखशमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादिसम्पदम् शत्रुनाशं कुरु क्षिप्रम् दारिद्र्यं हर मे प्रभो सुखदुःखप्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे मुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा
कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायण प्रियै दारिद्र्य दुःख शमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादि सम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो सुख दुःख प्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम् श्रीलक्ष्मीनारायण स्तोत्रम् नारायणं पद्मनेत्रं लक्ष्मीपतिं दुःखनाशनम् अनन्तशायिं विश्वेशं वेदवन्द्यं नमाम्यहम् नमस्तेऽस्तु महालक्ष्म्यै नमो नारायणप्रियै सिद्धिबुद्धिप्रदे देवे भुक्तिमुक्तिप्रदायिनी आनन्दकान्तार रमा कामिनी लोकविश्रुता श्रीभाग्यदायिनीं लक्ष्मीं नमामि जगतां जननीं जय लक्ष्मीपते विष्णुः नमो नारायण प्रियै दारिद्र्य दुःख शमने नमो नारायणाय नमः लक्ष्मीपते पादयुगं नित्यं भजामि भक्तितः नेत्रे मे सर्वकार्याणि सफलं भवतु सर्वदा लक्ष्मी त्वं सर्वलोकानां त्वमेव शुभकारिणी नारायणेन संयुक्ता भव मे सर्वदा कृपाम् आरोग्यं देहि मे नित्यं पुत्रपौत्रादि सम्पदं शत्रुनाशं कुरु क्षिप्रं दारिद्र्यं हर मे प्रभो सुख दुःख प्रदे देवी त्वमेव शरणं मम अखण्ड सौभाग्यं देहि मे स्थिरलक्ष्मीं च सर्वदा ऋणरोगभयं त्वं हि दारिद्र्यं चापि नाशय श्रीमन्नारायणो देवः सर्वशान्तिं प्रयच्छति नारायणं स्तोत्रमेतत्समाहित न तस्य जायते पीडा लक्ष्मीस्तस्य गृहे स्थिरा नमो नारायणायैव नमो लक्ष्मीप्रियाय च इति स्तोत्रम्